स्तुतिः। नमो भगवते तुभ्यं देवदेव जगत्पते त्वदाधारमिदं सर्वं जगदेतच्च चराचरम्। एतलिङ्गं त्वया विष्णो धृतं वै पीठरूपिणा अवतारः कृतः पूर्वं स्मदर्थे त्वया प्रभो। मत्स्यो भूत्वा त्वया वेदः स्थापिता ब्रह्मणो मुखे हयग्रीवस्वरूपेण घातितौ मधुकैटभौ। तथा कमठरूपेण धृतो वै मन्दराचलः वराहरूपमस्थाय हिरण्याक्षो हतसत्त्वया। हिरण्यकशिपुदैत्यो नरसिंहरूपिणा हतः। तथा चैव बलिबर्धो दैत्यो वामनरूपिणा भृगूणामन्वये भूत्वा कार्तवीर्यात्मजो हतः। हता दैत्या सत्त्वया विष्णो त्वमेव परिपालकः। रावणस्य भयात्तस्मात्त्रातुमर्हसि च ध्रुवम्। ब्रह्मोवाच देवदेव जगन्नाथ सुरासुरनमस्कृत पुण्यश्लोकाव्ययानन्त परमात्मन् नमोऽस्तु ते। यज्ञोऽसि यज्ञरूपोऽसि यज्ञाङ्गोऽसि रमापते। ततोऽद्य कृपया विष्णो देवानां वरदो भव। गुरोरवज्ञया चाद्य भ्रष्टराज्यः शतक्रतुः जातः सुरर्षिभिः साकं तस्मादेनं समुद्धर। नमो भगवते तुभ्यं देवदेव जगत्पते त्वदाधारमिदं सर्वं जगदेतच्च चराचरम्। एतलिङ्गं त्वया विष्णो धृतं वै पीठरूपिणा अवतारः कृतः पूर्वं स्मदर्थे त्वया प्रभो। मत्स्यो भूत्वा त्वया वेदः स्थापिता ब्रह्मणो मुखे हयग्रीवस्वरूपेण घातितौ मधुकैटभौ। तथा कमठरूपेण धृतो वै मन्दराचलः वराहरूपमस्थाय हिरण्याक्षो हतसत्त्वया। हिरण्यकशिपुदैत्यो नरसिंहरूपिणा हतः। तथा चैव बलिबर्धो दैत्यो वामनरूपिणा भृगूणामन्वये भूत्वा कार्तवीर्यात्मजो हतः। हता दैत्या सत्त्वया विष्णो त्वमेव परिपालकः। रावणस्य भयात्तस्मात्त्रातुमर्हसि च ध्रुवम्। ब्रह्मोवाच देवदेव जगन्नाथ सुरासुरनमस्कृत पुण्यश्लोकाव्ययानन्त परमात्मन् नमोऽस्तु ते। यज्ञोऽसि यज्ञरूपोऽसि यज्ञाङ्गोऽसि रमापते। ततोऽद्य कृपया विष्णो देवानां वरदो भव। गुरोरवज्ञया चाद्य भ्रष्टराज्यः शतक्रतुः जातः सुरर्षिभिः साकं तस्मादेनं समुद्धर। नमो भगवते तुभ्यं देवदेव जगत्पते त्वदाधारमिदं सर्वं जगदेतच्च चराचरम्। एतलिङ्गं त्वया विष्णो धृतं वै पीठरूपिणा अवतारः कृतः पूर्वं स्मदर्थे त्वया प्रभो। मत्स्यो भूत्वा त्वया वेदः स्थापिता ब्रह्मणो मुखे हैग्रीवस्वरूपेण घातितौ मधुकैटभौ। तथा कमठरूपेण धृतो वै मन्दराचलः वराहरूपमस्थाय हिरण्याक्षो हतसत्त्वया। हिरण्यकशिपुदैत्यो नरसिंहरूपिणा हतः तथा चैव बलिबर्धो दैत्यो वामनरूपिणा। भृगूणामन्वये भूत्वा कार्तवीर्यात्मजो हतः हता दैत्या सत्त्वया विष्णो त्वमेव परिपालकः। रावणस्य भयात्तस्मात्त्रातुमर्हसि च ध्रुवम्। ब्रह्मोवाच देवदेव जगन्नाथ सुरासुरनमस्कृत पुण्यश्लोकाव्ययानन्त परमात्मन् नमोऽस्तु ते। यज्ञोऽसि यज्ञरूपोऽसि यज्ञाङ्गोऽसि रमापते ततोऽद्य कृपया विष्णो देवानां वरदो भव। गुरोरवज्ञया चाद्य भ्रष्टराज्यः शतक्रतुः जातः सुरर्षिभिः साकं तस्मादेनं समुद्धर। नमो भगवते तुभ्यं देवदेव जगत्पते त्वदाधारमिदं सर्वं जगदेतच्च चराचरम्। एतलिङ्गं त्वया विष्णो धृतं वै पीठरूपिणा अवतारः कृतः पूर्वं स्मदर्थे त्वया प्रभो। मत्स्यो भूत्वा त्वया वेदः स्थापिता ब्रह्मणो मुखे हैग्रीवस्वरूपेण घातितौ मधुकैटभौ। तथा कमठरूपेण धृतो वै मन्दराचलः वराहरूपमस्थाय हिरण्याक्षो हतसत्त्वया। हिरण्यकशिपुदैत्यो नरसिंहरूपिणा हतः तथा चैव बलिबर्धो दैत्यो वामनरूपिणा। भृगूणामन्वये भूत्वा कार्तवीर्यात्मजो हतः हता दैत्या सत्त्वया विष्णो त्वमेव परिपालकः। रावणस्य भयात्तस्मात्त्रातुमर्हसि च ध्रुवम्। ब्रह्मोवाच देवदेव जगन्नाथ सुरासुरनमस्कृत पुण्यश्लोकाव्ययानन्त परमात्मन् नमोऽस्तु ते। यज्ञोऽसि यज्ञरूपोऽसि यज्ञाङ्गोऽसि रमापते ततोऽद्य कृपया विष्णो देवानां वरदो भव। गुरोरवज्ञया चाद्य भ्रष्टराज्यः शतक्रतुः जातः सुरर्षिभिः साकं तस्मादेनं समुद्धर। नमो भगवते तुभ्यं देवदेव जगत्पते त्वदाधारमिदं सर्वं जगदेतच्च चराचरम्। एतलिङ्गं त्वया विष्णो धृतं वै पीठरूपिणा अवतारः कृतः पूर्वं स्मदर्थे त्वया प्रभो। मत्स्यो भूत्वा त्वया वेदः स्थापिता ब्रह्मणो मुखे हैग्रीवस्वरूपेण घातितौ मधुकैटभौ। तथा कमठरूपेण धृतो वै मन्दराचलः वराहरूपमस्थाय हिरण्याक्षो हतसत्त्वया। हिरण्यकशिपुदैत्यो नरसिंहरूपिणा हतः। तथा चैव बलिबर्धो दैत्यो वामनरूपिणा भृगूणामन्वये भूत्वा कार्तवीर्यात्मजो हतः। हता दैत्या सत्त्वया विष्णो त्वमेव परिपालकः। रावणस्य भयात्तस्मात्त्रातुमर्हसि च ध्रुवम्। ब्रह्मोवाच देवदेव जगन्नाथ सुरासुरनमस्कृत पुण्यश्लोकाव्ययानन्त परमात्मन् नमोऽस्तु ते। यज्ञोऽसि यज्ञरूपोऽसि यज्ञाङ्गोऽसि रमापते। ततोऽद्य कृपया विष्णो देवानां वरदो भव। गुरोरवज्ञया चाद्य भ्रष्टराज्यः शतक्रतुः जातः सुरर्षिभिः साकं तस्मादेनं समुद्धर। नमो भगवते तुभ्यं देवदेव जगत्पते त्वदाधारमिदं सर्वं जगदेतच्च चराचरम्। एतलिङ्गं त्वया विष्णो धृतं वै पीठरूपिणा अवतारः कृतः पूर्वं स्मदर्थे त्वया प्रभो। मत्स्यो भूत्वा त्वया वेदः स्थापिता ब्रह्मणो मुखे हैग्रीवस्वरूपेण घातितौ मधुकैटभौ। तथा कमठरूपेण धृतो वै मन्दराचलः वराहरूपमस्थाय हिरण्याक्षो हतसत्त्वया। हिरण्यकशिपुदैत्यो नरसिंहरूपिणा हतः। तथा चैव बलिबर्धो दैत्यो वामनरूपिणा भृगूणामन्वये भूत्वा कार्तवीर्यात्मजो हतः। हता दैत्या सत्त्वया विष्णो त्वमेव परिपालकः। रावणस्य भयात्तस्मात्त्रातुमर्हसि च ध्रुवम्। ब्रह्मोवाच देवदेव जगन्नाथ सुरासुरनमस्कृत पुण्यश्लोकाव्ययानन्त परमात्मन् नमोऽस्तु ते। यज्ञोऽसि यज्ञरूपोऽसि यज्ञाङ्गोऽसि रमापते। ततोऽद्य कृपया विष्णो देवानां वरदो भव। गुरोरवज्ञया चाद्य भ्रष्टराज्यः शतक्रतुः जातः सुरर्षिभिः साकं तस्मादेनं समुद्धर। नमो भगवते तुभ्यं देवदेव। जगत्पते। त्वदाधारमिदं सर्वं जगदेतच्च चराचरम्। एतलिङ्गं त्वया विष्णो धृतं वै पीठरूपिणा। अवतारः कृतः पूर्वं स्मदर्थे त्वया प्रभो। मत्स्यो भूत्वा त्वया वेदः स्थापिता ब्रह्मणो मुखे। हैग्रीवस्वरूपेण घातितौ मधुकैटभौ। तथा कमठरूपेण धृतो वै मन्दराचलः। वराहरूपमस्थाय हिरण्याक्षो हतसत्त्वया। हिरण्यकशिपुदैत्यो नरसिंहरूपिणा हतः। तथा चैव बलिबर्धो दैत्यो वामनरूपिणा। भृगूणामन्वये भूत्वा कार्तवीर्यात्मजो हतः। हता दैत्या सत्त्वया विष्णो त्वमेव परिपालकः। रावणस्य भयात्तस्मात्त्रातुमर्हसि च ध्रुवम्। ब्रह्मोवाच। देवदेव जगन्नाथ सुरासुरनमस्कृत। पुण्यश्लोकाव्ययानन्त परमात्मन् नमोऽस्तु ते। यज्ञोऽसि यज्ञरूपोऽसि यज्ञाङ्गोऽसि रमापते। ततोऽद्य कृपया विष्णो देवानां वरदो भव। गुरोरवज्ञया चाद्य भ्रष्टराज्यः शतक्रतुः। जातः सुरर्षिभिः साकं तस्मादेनं समुद्धर। नमो भगवते तुभ्यं देवदेव जगत्पते। त्वदाधारमिदं सर्वं जगदेतच्च चराचरम्। एतलिङ्गं त्वया विष्णो धृतं वै पीठरूपिणा। अवतारः कृतः पूर्वं स्मदर्थे त्वया प्रभो। मत्स्यो भूत्वा त्वया वेदः स्थापिता ब्रह्मणो मुखे। हैग्रीवस्वरूपेण घातितौ मधुकैटभौ। तथा कमठरूपेण धृतो वै मन्दराचलः। वराहरूपमस्थाय हिरण्याक्षो हतसत्त्वया। हिरण्यकशिपुदैत्यो नरसिंहरूपिणा हतः। तथा चैव बलिबर्धो दैत्यो वामनरूपिणा। भृगूणामन्वये भूत्वा कार्तवीर्यात्मजो हतः। हता दैत्या सत्त्वया विष्णो त्वमेव परिपालकः। रावणस्य भयात्तस्मात्त्रातुमर्हसि च ध्रुवम्। ब्रह्मोवाच। देवदेव जगन्नाथ सुरासुरनमस्कृत। पुण्यश्लोकाव्ययानन्त परमात्मन् नमोऽस्तु ते। यज्ञोऽसि यज्ञरूपोऽसि यज्ञाङ्गोऽसि रमापते। ततोऽद्य कृपया विष्णो देवानां वरदो भव। गुरोरवज्ञया चाद्य भ्रष्टराज्यः शतक्रतुः। जातः सुरर्षिभिः साकं तस्मादेनं समुद्धर। नमो भगवते तुभ्यं देवदेव जगत्पते। त्वदाधारमिदं सर्वं जगदेतच्च चराचरम्। एतलिङ्गं त्वया विष्णो धृतं वै पीठरूपिणा। अवतारः कृतः पूर्वं स्मदर्थे त्वया प्रभो। मत्स्यो भूत्वा त्वया वेदः स्थापिता ब्रह्मणो मुखे। हैग्रीवस्वरूपेण घातितौ मधुकैटभौ। तथा कमठरूपेण धृतो वै मन्दराचलः। वराहरूपमस्थाय हिरण्याक्षो हतसत्त्वया। हिरण्यकशिपुदैत्यो नरसिंहरूपिणा हतः। तथा चैव बलिबर्धो दैत्यो वामनरूपिणा। भृगूनामन्वये भूत्वा कार्तवीर्यात्मजो हतः। हता दैत्या सत्त्वया विष्णो त्वमेव परिपालकः। रावणस्य भयात्तस्मात्त्रातुमर्हसि च ध्रुवम्। ब्रह्मोवाच। देवदेव जगन्नाथ सुरासुरनमस्कृत। पुण्यश्लोकाव्ययानन्त परमात्मन् नमोऽस्तु ते। यज्ञोऽसि यज्ञरूपोऽसि यज्ञाङ्गोऽसि रमापते। ततोऽद्य कृपया विष्णो देवानां वरदो भव। गुरोरवज्ञया चाद्य भ्रष्टराज्यः शतक्रतुः। जातः सुरर्षिभिः साकं तस्मादेनं समुद्धर। नमो भगवते तुभ्यं देवदेव जगत्पते। त्वदाधारमिदं सर्वं जगदेतच्च चराचरम्। एतलिङ्गं त्वया विष्णो धृतं वै पीठरूपिणा। अवतारः कृतः पूर्वं स्मदर्थे त्वया प्रभो। मत्स्यो भूत्वा त्वया वेदः स्थापिता ब्रह्मणो मुखे। हैग्रीवस्वरूपेण घातितौ मधुकैटभौ। तथा कमठरूपेण धृतो वै मन्दराचलः। वराहरूपमस्थाय हिरण्याक्षो हतसत्त्वया। हिरण्यकशिपुदैत्यो नरसिंहरूपिणा हतः। तथा चैव बलिबर्धो दैत्यो वामनरूपिणा। भृगूनामन्वये भूत्वा कार्तवीर्यात्मजो हतः। हता दैत्या सत्त्वया विष्णो त्वमेव परिपालकः। रावणस्य भयात्तस्मात्त्रातुमर्हसि च ध्रुवम्। ब्रह्मोवाच। देवदेव जगन्नाथ सुरासुरनमस्कृत। पुण्यश्लोकाव्ययानन्त परमात्मन् नमोऽस्तु ते। यज्ञोऽसि यज्ञरूपोऽसि यज्ञाङ्गोऽसि रमापते। ततोऽद्य कृपया विष्णो देवानां वरदो भव। गुरोरवज्ञया चाद्य भ्रष्टराज्यः शतक्रतुः। जातः सुरर्षिभिः साकं तस्मादेनं समुद्धर। नमो भगवते तुभ्यं देवदेव जगत्पते। त्वदाधारमिदं सर्वं जगदेतच्च चराचरम्। एतलिङ्गं त्वया विष्णो धृतं वै पीठरूपिणा। अवतारः कृतः पूर्वं स्मदर्थे त्वया प्रभो। मत्स्यो भूत्वा त्वया वेदः स्थापिता ब्रह्मणो मुखे। हैग्रीवस्वरूपेण घातितौ मधुकैटभौ। तथा कमठरूपेण धृतो वै मन्दराचलः। वराहरूपमस्थाय हिरण्याक्षो हतसत्त्वया। हिरण्यकशिपुदैत्यो नरसिंहरूपिणा हतः। तथा चैव बलिबर्धो दैत्यो वामनरूपिणा। भृगूणामन्वये भूत्वा कार्तवीर्यात्मजो हतः। हता दैत्या सत्त्वया विष्णो त्वमेव परिपालकः। रावणस्य भयात्तस्मात्त्रातुमर्हसि च ध्रुवम्। ब्रह्मोवाच। देवदेव जगन्नाथ सुरासुरनमस्कृत। पुण्यश्लोकाव्ययानन्त परमात्मन् नमोऽस्तु ते। यज्ञोऽसि यज्ञरूपोऽसि यज्ञाङ्गोऽसि रमापते। ततोऽद्य कृपया विष्णो देवानां वरदो भव। गुरोरवज्ञया चाद्य भ्रष्टराज्यः शतक्रतुः। जातः सुरर्षिभिः साकं तस्मादेनं समुद्धर। इति स्कन्दपुराण महेश्वरखंड केदारखंडांतर्गता विष्णुस्तुतिः सम्पूर्णम्।